संन्यासः कर्मयोगश्च निःश्रेयस्य करौ बुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते ज्ञेयसा नित्यसंन्यासी यो द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं वन्दात्रमुच्यते साङ्ख्ययोगो पृथक् बाला प्रवधन्ति न पाण्डिताः एकम् अपि आस्थिता सम्यग् उभयोर्विन्दते फलं यस्सङ्ख्ये प्राप्यते स्थानं तद्योगैरपि गम्यते एकं सङ्ख्यं च योगं च या पश्यति सा पश्यति संन्यासस्तु महाबाहो दुःखम् आप्तुम् अयोगतः योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वानपि न लिप्यते नैव किश्चित्करोमिति युक्तो मन्येत तत्तवित् पश्यान् श्रृण्वन् स्पृशन् जिघ्रन् आस्नन् गच्छन् स्वपन् स्वचन् प्रलापन् विसृजन् गृह्णन् इन्द्रियानिन्द्रियार्थेषु वर्धन्ता इति धारयन् ब्रह्माणि आदय कर्माणि सङ्गं त्यक्ता करोति यः लिप्यतेन स पापेन पद्मपात्रमिवाम्बसा कायेन मनसा बुद्ध्या केवले इन्द्रियेरपि योगिना कर्म कुर्वन्ति सङ्गं तक्तात्मशुद्धै युक्तकर्मा फलं त्यक्त्वा शान्तिमाप्नोति आयुक्ता आयुक्तकामकारेण फले शक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यासस्थे सुखं वसि नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न न कर्माणि लोकस्य सृजप्रभुः न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते नादत्ते कश्चित्पापं न ना चैव सकृतिं विभुः अज्ञानेन ज्ञानं तेन मुह्यन्ति जान्तवाः ज्ञानेन ना तु तद् ज्ञानम् येषां नासितुमात्मनः आदित्यवज्ञानं प्रकाशयति तत्परम् तद्बुद्धयस्तद् आत्मानस्तन्निस्तत्परायणः गच्छन्ति अपुनर्वृतं ज्ञाननिर्धूतकल्मषः विद्याविनयसम्पन्ने ब्राह्मणे गविहस्तिनि सुनीचैव सपाके च पण्डिता समदर्शिनः इहैवस्तेर्जितः सर्गो येषां सम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्माद्ब्रह्माणि ते स्थिताः नाप्रहृष्येत्प्रियं प्राप्य न द्विजे प्राप्य चाप्रियं स्थिराबुद्धिरसंमूढो ब्रह्मविद्ब्रह्मणि स्थिताः बाह्यस्पर्शेष् अशक्तात्मा विञ्जाति आत्मनि यत् सुखं सा ब्रह्मयोगयुक्तात्मा सुखम् अक्षम् ये ते संस्पर्शजा भोगा दुःखयोनाय एव ते आधि कौन्थेया न ते शूरमते बुधाः शक्नोति हैव स्यासोढुं प्राक् शरीराविमुक्षणात् कामक्रोधोद्भवं वेगं सा युक्ता सा सुखी नरः योऽन्ता सुखोऽन्तरामस्ततान्तर्ज्योतिरेवयः सयोगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणं ऋषयाक्षीणकल्मषः छिन्नद्वैथा यदात्मानः सर्वभूता हि तेरताः कामाक्रोधाविमुक्तानां याथिनां यत अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनां स्पर्शान् कृत्वा बहिर्बाह्यं चक्षुर्चैवान्तरे ब्रूः प्राणापानो समो कृत्वा नाशाभ्यन्तरचारिणो यथेन्द्रियामनो बुद्धिर्मुनिर्मोक्षापरायणः विगतेच्छाभयाक्रोधाय सदा मुक्त एव सः भोक्तारां यज्ञतपसां सर्वलोकामहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मांसां तिरुचति हरे कृष्ण हरे कृष्ण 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 हरे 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 राम हरे राम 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 हरे हरे